श्रीरेणुकास्तोत्रम् शिवां शान्तरूपां मनोवागतीतां निजानन्दपूर्णां सदाद्वैतरूपां परां वेदगम्यां परब्रह्मरूपां भजे रेणुकां सर्वलोकैकवेद्याम् सदाचारसद्भक्तिबोधादिवीर्या गुरोरङ्घ्रिशुश्रूषया मुख्यवृत्त्या सुवेद्या सुलभ्या परानन्दपूर्णा भजे रेणुकां तां विमोहप्रशान्त्यै। श्रुतिर्नेति नेतीति सर्वं निरस्य वदत्येकमाद्यं विभुं चित्सुखं यत् तदेवावशिष्टं स्वरूपं विशुद्धं भजे रेणुकां तां सदा मृत्युहीनाम्। यदानन्दसिन्धौ निमग्नो न पश्चेत् अहो कर्मजालं फलं वा तदीयं न जैवं न शैवं जगन्नैव मायां चिदेकस्वरूपां भजे रेणुकां ताम्। अनेकान्तिकां सर्वभेदातिरूपां तमोज्ञानदुःखातिगां शुद्धरूपां सदाध्यात्मविद्याप्रदानैकशीलां भजे रेणुकां मुक्तिसौख्याधिदेवीम्। त्रितापप्रशान्त्यै समाराध्यमानां सदा जीवलोके स्वसौख्यप्रदात्रीं भवोम्बोधिसेतुं चिदानन्दकन्दां भजे रेणुकां ज्ञानमुद्रैकलक्ष्याम्। सदा भक्तहृत्कौमुदीं भद्रभद्रां सदोङ्कारवाच्यां वरेण्यां शरेण्यां स्वभक्तार्तिनाशां शुभाङ्गां गुणाढ्यां भजे रेणुकां भक्तसौख्याब्धिरूपाम्। सदा भक्तवात्सल्यपूर्णां सुरम्यां सुरेन्द्रादिभिः स्तूयमानां सुसूक्तैः सदा भक्तवृन्दैश्च संसेव्यमानां भजे रेणुकां भक्तभाग्यां भवानीम्। पठेद्यो सदा भक्तियुक्तो विशुद्धः स्ववर्णाश्रमाचारतो नित्ययुक्तः समुक्तः कृतिरेणुकायाः प्रसादात् सदा राजते राजते लोकपूज्यः। इति श्रीमत्परमहंस परिव्राजकाचार्य सद्गुरु भगवता श्रीधरस्वामिना विरचित श्रीरेणुकास्तोत्रं सम्पूर्णम्।